संसुबोधिताय तस्मै नकाराय नमः शिवाय। शिवाय भोरे वैजनाथवृन्द सूर्याय दक्षा धरणासकाय श्रीनीलकण्ठाय वृषोदराय तस्मै शिवाय नमः शिवाय। स्वरूपाय जटाधराय दीनासहस्राय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय। तस्मै यकाराय नमः शिवाय। तस्मै यकाराय नमः शिवाय। इदं सर्वं शिवाय शिवाय महादेवाय बाबा विश्वनाथ महादेव समर्पयामि। गंगोदेव तदा शान्ति पुरुषं एकाग्रे नन्दामेन गंगभद्रा सरस्वती गंगा सर्वनाशदैवं स्नानार्थं प्रतिगृहीताभ्यो प्रणतदर्शनं गन्धपुष्पभेदसापूर्णकरं गृहाय शिवाय महाभद्राय विश्वनाथ महाभद्राय इदं समर्पयामि। सुतदर्शनं समर्पयामि। समर्पयामि। ॐ शिखरं दिव्यो गन्ध्याद्यं गन्धवर्धनम् आग्नेयो सर्वदेवां चन्दनं प्रतिगृहीतम्। ॐ शिखरं दिव्यो गन्ध्याद्यं गन्धवर्धनम् आग्नेयो सर्वदेवानां चन्दनं प्रतिगृहीतम्। ॐ गदाश्रेष्ठ कुङ्कुमादे सुवासित मयं गृहाणां परमेश्वरम्। ॐ सुवर्णानि सुगन्ध्यानि मारित्याङ्गिरो मायावतानि पदार्थं पुष्पाणि प्रतिगृहीतम्। ॐ नानावर्णपुष्पाणि पद्मगर्भरक्तके मन्दारपरिजातानि पुष्पाणि ॐ चन्द्रदेव प्रलोनेशो घनासो वातप्रमिहां रतन्ति जागृतस्य धारावसंवादिनि कष्टं गुणमना एवं ध्यायमुक्तन्मये संचारो चन्द्रा गतांस पंचवक्रं शिवाय विश्वनाथ महाभद्राय शिवां देवं वाकाराय देवा सर्वव्यापिमहेश्वरः जो गुरो सर्वदेवान्यकारायो इदं श्रागं शिवाय नमः शिवाय महारुद्राय ॐ नमः शिवाय हर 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 हर। समस्त भक्तों का मनमान सपन करियांत्यादि कायिक वार्षिक मन करियांत्यादि ग्रह तुलसन करियांत्यादि धन्य धन्य लाभ करियांत्यादि जे ग्रह से ग्रह सर्व ऋषण करियांत्यादि सर्व करियांत्यादि ग्रह तुलसन करियांत्यादि श्री बाबा विश्वनाथ महारुद्राय चरणारविंद सह मंत्र सह चंदन सपुष्पयो सदशाकलं समर्पयामि नमः शिवाय महारुद्राय विश्वनाथ महारुद्राय दिवानंदाय च आसमप्रज्ञामासुतानां सुद्रे समावाहनं संस्थापन सन्निधानं। सन्निधान सन्निरोधन सेनाभगं मुद्रा अमृतं महामृतं शिवाय महारुद्राय विश्वनाथ महारुद्राय ईशनजन्त्राणाय स्वाहाव्यानाय स्वाहाव्यानाय स्वात्मानाय स्वाहापानाय स्वात्मने स्वाहा ईशन्तनित्यादित्यासंसदाय स्वासन्तमिदामहेशुगन्धिं शिवाय महारुद्राय ईशनजन्त्राणाय स्वाहा ज्ञानाय स्वाहा दानाय स्वाहा समानाय स्वाहापानाय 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 स्वाहा सन्दनद्यात्मत्यात्मं सदाय स्वाहा आस्मिन् नमः परमात्मन् विराजन्तं प्रक्षाल्य इदम् आवाहन संस्थापन सन्निधान सन्निरोधन सकलीकरण अवगुण्ठन गुण्ठन गुण्ठन धेन्मुद्रा अमृतं महामुद्रं परिविगतं दोषयते ओं त्रयं कुञ्जामहे सुगन्धिं पुष्टिवर्धनं कृपायुगैकवन्दनात् मृत्युर्मुखे मङ्गलं शिवाय शिवपरिवाराय सन्तन्त्राणाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहापानाय स्वाहापानाय स्वाहा सन्दनद्यात्मत्यात्मं सदाय स्वाहा नमः परमात्मने नमः गिरात्मं प्रक्षालयतु ओं शरीरवशं देवं वन्दिनां दुरितामया दीपौघ्रं देवसं त्रैलोक्यं दिनिरापं दीपं ज्योति परं ब्रह्म दीपं ज्योति जनार्दनः दीपं ज्योति अर्धपापो सन्ध्यादीपं नमस्ते। ओं अग्निप्रज्वलितो वन्दे जातवेदोदासनः हिरण्यसुवर्णमूलं धातार विश्वतमुखः। ओं तं ब्रह्मा तं विष्णु तं रुद्र प्रजापति त्वमेव जगतानाथ अग्निदेव नमस्ते। ॐ गर्भो रागौ।